Hey friends, I see you are watching this video, but don't forget to subscribe to my channel. If you enjoy it, make sure to like, comment, and share. Don't skip, watch till the end. There's some super interesting content waiting. Support me and hit that subscribe button. नमो भगवते वासुदेवाय गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोधरं धीरं तं वन्दे गोमती प्रियम् नारायणं निराकारं नरवीरं नरोत्तमं नरसिंहं नागनाथं च तं वन्दे नरकान्तकं नारायणं निराकारं नरवीरं नरोत्तमं नरसिंहं नागनाथं च तं वन्दे नरकान्तकम् पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरम् पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरम् नारायणं निराकारं नरवीरं नरोत्तमं नरसिंहं नागनाथं च तं वन्दे नरकान्तकं नारायणं निराकारं नरवीरं नरोत्तमं नरसिंहं नागनाथं च तं वन्दे नरकान्तकम् राघवं रामचन्द्रं च रावणारी रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम् राघवं रामचन्द्रं च रावणारी रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम् नारायणं निराकारं नरवीरं नरोत्तमं नरसिंहं नागनाथं च तं वन्दे नरकान्तकम् नारायणं निराकारं नरवीरं नरोत्तमं नरसिंहं नागनाथं च तं वन्दे नरकान्तकम् ॐ नमो भगवते वासुदेवाय गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोधरं धीरं तं वन्दे गोमतीप्रियम् नारायणं निराकारं नरवीरं नरोत्तमं नरसिंहं नागनाथं च तं वन्दे नरकान्तकम् पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरम् राघवं रामचन्द्रं च रावणारी रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम् वामनं विश्वरूपं च वासुदेवं च विठ्ठलम् विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभम् नारायणं निराकारं